ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः। गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। धूमज्योतिःसलिलमरुतां सन्निपातः क्व मेघः सन्देशार्थाः क्व पटुकरणैः प्राणिभिः प्रापणीयाः इत्यौत्सुक्यादपरिगणयन् गुह्यकस्तं ययाचे कामार्ता हि प्रकृतिकृपणाश्चेतना चेतनेषु धूमज्योतिःसलिलमरुतां सन्निपातः क्व मेघः। धूमज्यो धूमज्योतिःसलिलमरुतां सन्निपातः क्व मेघः। धूमज्योतिःसलिलमरुतां सन्निपातः क्व मेघः। सन्देशार्थाः क्व पटुकरणैः प्राणिभिः प्रापणीयाः सन्देशार्थाः क्वपटुकरणैः प्राणिभिः प्रापणीयाः। सन्देशार्थाः क्वपटु क्वपटुकरणैः प्राणिभिः प्रापणीयाः। इत्यौत्सुक्यादपरिगणयन् गुह्यकस्तं ययाचे इत्यौत्सुक्यादपरि इत्यौत्सुक्यात् इत्यौत्सुक्यादपरिगणयन् गुह्यकस्तं ययाचे। इत्यौत्सुक्यादपरिगणयन् यौत्सुक्यात् आ, इत्यौत्सु इत्योत्सुक्यादपरिगणयन् गुह्यकस्तं ययाचे। कामार्ता हि प्रकृतिकृपणाश्चेतना चेतनेषु कामार्ता हि प्रकृतिकृपणाश्चेतनाचेतनेषु। कामार्ता हि प्रकृतिकृपणाश्चेतनाचेतनेषु। पदविभागम् आ, धूमज्योतिः सलिलमरुतां सन्निपातः क्व मेघाः संदेशार्थाः क्व ఇక్కడ पटुकरणैः। ఒకటే ఒకటే పదం ఇది ధూమజ్యోతి సలిల మరుతాం అనేది ओ धूमज्योतिःसलिलमरुतां सन्निपातः क्व मेघः सन्देशार्थाः क्व पटुकरणैः प्राणिभिः प्रापणीयाः। आ, इति औ औत्सुक्यात् अपरिगणयन् गुह्यकस्तं హ్యకః गुह्यकः तं ययाचे। कामार्ताः हि प्रकृति प्रकृतिकृपणाः चेतना चेतनाचेतनेषु। चेतनाचेतनेषु ఇక్కడ క్రియాపదం వచ్చేసరికి యయాచే. యయాచే అంటే యాచించనట అంటే దదాతి అనే అర్థం ఆహా అనుకుంటా. ఆహా అడగటం ఓ ఓ అడగటం. యాచే కామార్తాः. కహ యయాచే యయాచే అనేది ఏకవచనం ఓ ఏకవచనం. ఓకే. అయితే
मेघः గుహ్యకః యయాచే. ఓ గుహ్యకः యయాచే క్వ అప్పుడు అనే శబ్దం ఎక్కడ ఇంత ముందర ఎక్కడ విన్నాం మనం? ఆమ్, విన్నట్టు గుర్తు కానీ కిరాతార్జునంలో వచ్చింది కదా. కిరాతార్జున ఉమ్. అంటే అది దానికి అర్థం లాంటిది అంతగా అంటే తూ లాగా అంటే ఎక్కడ అని అర్థం వస్తుంది. ఓ ఉమ్. సరే, ప్రస్తుతానికి గుహ్యకః యయాచే. కథం భూతః? గుహ్య గుహ్యకः సన్నిపాతः గుహ్యకः కాదు కాదు, అపరిగణయన్. अपरिगणयन् गुह्यकः ययाचे కం యయాచే? आ, కం యయాచే. तं ययाचे तं కస్మాత్ అపరిగణయన్? इत्यौत् इति ఔత్సుక్యాత్. औत्सुक्यात् ఔత్సుక్యాత్ औत्सुक्यात् अपरिगणयन् అపరిగణయన్. गुह्यकः तं ययाचे కిమితి ఔత్సుక్యాత్? आ, पटुकरणैः प्राणिभिः प्रापणीयाः इति औत्सुक्यात् पाटुकरणैः प्राणिभिः प्रापणीयाः सन्देशार्थाः क्व धूमज्योतिस्सलिलमरुतां सन्निपातः मेघः क्व इति औत्सुक्यात् अपरिगणयन्. అంటే దీనికి ఎలా ఉంటుందంటే నేనే చెప్తాను. ధూమజ్యోతిస్సలిలమరుతాం సన్నిపాతः మేఘः క్వ పటుకరణైः ప్రాణిభిः ప్రాపణీయాः సందేశార్థాः క్వ इति औत्सुक्यात् अपरिगणयन् गुह्यकः तं ययाचे. हि कामार्ताः చేతనాచేతనేషు ప్రకృతికృపణాः కామార్తాः కాదు కాదు కామార్తాः చేతనాచేతనేషు ప్రకృతికృపణాः భవంతి. తను చెప్తావా అన్వయం? धूमज्योतिस्सलिलमरुतां मेघः సన్నిపాతः మేఘः క్వ सन्निपातः मेघः क्व पटुकरणैः प्राणिभिः प्रापणीयाः सन्देशार्थाः क्व इति औत्सुक्यात् अपरिगणयन् गुह्यकः तं ययाचे हि कामार्ताः चेतनाचेतनेषु प्रकृतिकृपणाः भवन्ति. ఇక్కడ చెప్తుంది ఏంటి అంటే ధూమజ్యోతిస్సలిల మరుతాం. ధూమః నామ జ్ఞాయతే. ధూమః ఆల్ ఏంటది పొగ. పొగ. ज्योतिः नाम अग्निः. सलिलं नाम किं? सलिलं नाम जलं. मरुत् नाम वायुः. तर्हि मेघे एते सर्वेपि सन्ति खलु. मेघे कश्चन अंशः धूमः नाम ग्यास् इत्यभिप्रायः. सः एवं श्वेतवर्णे दृश्यते खलु, ततः अपि गन्तुं शक्नुमः. तर्हि धूमः अस्ति, तत्र अग्निरस्ति, जलमस्ति, वायुः अस्ति. एतेषां सन्निपातः नाम समूहः भवति मेघः. एतादृशः मेघः कुत्र अस्ति नाम अयं स्वभावः, मेघस्य अयं स्वभावः. एतेषां चतुर्णामपि सन्निपातः एव मेघः इति. एवमेव पटुकरणैः प्राणिभिः प्रापणीयाः सन्देशार्थाः क्व. करणं नाम किं? प्रकृते इन्द्रियं.
अस्माकम् इन्द्रियाणि सन्ति। तर्हि पटुकरणैः नाम येषाम् इन्द्रियाणि पटूनि, पटूनि नाम दे आर् इन् देर् वर्किंग कंडीशन, they are able to grasp uh, respective subjects. नाम एकैकम् इन्द्रियम् एकैकं गृह्णाति खलु। चक्षुरिन्द्रियं रूपं गृह्णाति, कलर्, एवं रूपेण। तर्हि एतादृश पटुकरणैः प्राणिभिः अस्माकम् इन्द्रियाणि सन्ति, अतः वयं पटुकरणाः। तर्हि पटुकरणैः प्राणिभिः नाम मनुष्यैः प्रापणीयाः नाम प्रेषणीयाः सन्देशार्थाः क्व। ये सन्देशार्थाः नाम सन्देशविषयाः, सब्जेक्ट ऑफ मेसेज। तर्हि कुत्र अस्ति नाम किमपि किम् एकं विषयं कमपि अन्यस्मै वक्तव्यं चेत् अस्माकम् इन्द्रियाणि अपेक्षन्ते। तादृश विषयः कुत्र अस्ति, सन्देशः इति कुत्र अस्ति, मेघः इति कुत्र अस्ति। नाम मेघः तावत् किं पटुकरणः वा? मेघे इन्द्रियाणि सन्ति वा? न सन्ति। मेघस्तु किमस्ति? मेघस्तु धूमज्योतिस्सलिलमरुतां सन्निपातः अस्ति। अनन्तरं सन्देशः, इदानीं पूर्वस्मिन् श्लोके किम् उक्तवान्? सन्देशः किं प्रापणीयमस्ति तेन स्वप्रियायै इति मेघस्य आह्वानं कृतवान् इति पूर्वम् उक्तवान्। इदानीं भवति खलु, प्रश्नः भवति, मेघः कथं वा सन्देशं प्रापयितुं शक्नोति? मेघः एला पंपिंचगलदु कदा? ఎందుకు किमर्थम् इति चेत् सन्देशः कीदृशः भवति, कैः ज्ञातुं शक्यते? यस्य इन्द्रियाणि सन्ति। मेघे इन्द्रियाणि सन्ति वा? मेघे इन्द्रियाणि न सन्ति। तर्हि कथं वा इन्द्रियरहितः मेघः सन्देशं प्रापयितुं शक्नुयात्? क्व इत्यनेन किम्? इदं कुत्र अस्ति, तत् कुत्र अस्ति, अनयोः मध्ये सम्बन्धः एव नास्ति इत्यभिप्रायः। तर्हि इति औत्सुक्यादपरिगणयन्। औत्सुक्यम् అంటే ఏంటి? ఇక్కడ out of not curiosity but out of desperation. ఇక్కడ మన ఔత్సుక్యాత్ అంటే అలా తీసుకోవాలి. డెస్పరేట్, హీ ఈస్ డెస్పరేట్ అన్నమాట. तर्हि तस्मात् औत्सुक्यात् नाम तत्र अन्यः अपि अर्थः उक्तः, यः इष्टार्थप्रवेशः इति उच्यते। इष्टार्थप्रवेशः नाम इट्स् अ काइंड ऑफ डेस्परेसी. That means you have entered into the subject, I mean you are experiencing the subject of your desire. So you don't consider what is possible and what is not possible. Right? औत्सुक्यात् अपरिगणयन् नाम अत एव औत्सुक्य कारणादेव सः अपरिगणयन्, सः न परिगणयति। किमिति? किं न परिगणयति? सन्देशस्तावत् इन्द्रियाणि यस्य सन्ति सा खलु जानीयात्। मेघस्तु कथं वा जानाति अहं यद्वदामि सः कथं वा प्रेयसीं तत्सर्वं ब्रूयात् इत्यादिकं सर्वं न परिगणयति सः। अपरिगणयन् गुह्यकः नाम सः यक्षः तं मेघं ययाचे, याञ्चां कृतवान् नाम याचितवान्। ही आस्क्ड द क्लाउड, मेघान् अडिगाट्। इदं सर्वं हि किमर्थम् इदं सर्वम् इति चेत् कामार्ताः नाम कामेन आर्ताः नाम पीडिताः, कामेन पीडिताः, हू आर् किं who are in the influence of their desire इति वक्तुं शक्यते। कामार्ताः चेतनाचेतनेषु, चेतनं नाम किं? वयं चेतनाः, मेघः अचेतनः। चेतनाचेतनेषु प्रकृतिकृपणाः भवन्ति। प्रकृतिः नाम किं? स्वभावः। कृपणाः नाम तन्न जानन्ति। they will not be in a situation to evaluate whether this is possible or not. चेतनाचेतनेषु चेतनः पदार्थः खलु सन्देशार्थं जानीयात्, अचेतनः मेघः कथं वा सन्देशार्थं जानाति इत्यादिकं
तस्य स्वभावः नास्ति खलु सः इत्यादिकं न చింతయంతి తే సర్వే ఇది ఇది ఎట్లాంటిదనంటే మనకి కిరాతార్జునీయంలో కూడా వచ్చింది కదా ఏంటిది ప్రియం మనోహారి దుర్లభం వచః అంటే చివరి పాదంలో కొన్ని లైఫ్ నీతులు. కొన్ని నీతులు చెప్పినట్టు ఉంటుంది కదా ఇక్కడ కూడా అంటే ఒక స్టేట్మెంట్ ఏంటి ఈ స్టేట్మెంట్ యూ కెన్ ఈవెన్ అప్లై ఇట్ అవుట్ ఆఫ్ ది కాంటెక్స్ట్ ఆల్సో దిస్ యూనివర్సల్ ట్రూత్ లాంటిది కామార్తాః ప్రకృతి కృపణాః భవంతి చేతనా చేతనేషు if you are in the influence of your desire then you don't consider what is possible and what is not possible you will lose your what you call the evaluating capability అది ఇక్కడ చెప్తున్నారు అర్థమైందా భూమజ్యోతి సలిలమరుతాం సందే పటుకరణైః ప్రకృతికృపణాః చేతనాచేతనేషు धूमः च ज्योतिः च सलिलः च मरुत् च मरुतः तेषां मरुतां धूमज्योतिस्सलिलमरुतां संदेशार्थः संदेशार्थः संदेश संदेशः अर्थः यस्मै सः అంత అవసరం లేదు సందేశాः ఏవ అర్థాः సందేశార్థः ఎందుకంటే ఇక్కడ బహువ్రీహి ఆవశ్యకత ఉంది కరెక్ట్ విశేషణ పటుకరణైః పటుకరణైః పటుః అంటే అబిలిటీ అంటే సమర్థము సమర్థత కరణం నామ కరణం అంటే ఇంద్రియాలు ప్రాణిభి అని ఉంది చూసుకో పటుః కరణః కరణం పటుః కరణం యేషాం తే పటూని కరణాని యేషాం తే ప్రాణినః కామార్తాః కామేన అర్థాः కామార్తాः చేతనేషు చేతనః చ అచేతనః బహువచనంలో ఉంది కాబట్టి చేతనాశ్చ అచేతనాశ్చ చేతనాచేతనాః చేతనాశ్చ అచేతనాశ్చ చేతనాచేతనేషు చేతనాచేతనాః తేషు చేతనాచేతనేషు ఒకసారి శ్లోకం చదివేసి धूमज्योतिस्सलिलमरुतां सन्निपातः क्व मेघः संदेशार्थाः क्व पटुकरणैः प्राणिभिः प्रापणीयाः इत्योत्सुक्यादपरिगणयन् गुह्यकस्तं ययाचे कामार्ता हि प्रकृतिकृपणाश्चेतनाचेतनेषु కామార్తా హి ప్రకృతికృపణాశ్చేతనాచేతనేషు కామార్తా హి ప్రకృతికృపణాశ్చేతనాచేతనేషు